ॐ नमो भगवते वासुदेवाय। अथ त्रयोदशोऽध्यायः। सूत उवाच। विदुरस्तीर्थयात्रायां मैत्रेयादात्मनो गतिं ज्ञात्वा गाद्धास्तिनपुरं तयावाप्तविवित्सितः। यावतः कृतवान् प्रश्नान् क्षत्ता कौशारवाग्रतः। जातैकभक्तिर्गोविन्दे तेभ्यश्चोपररामः। तं बन्धुमागतं दृष्ट्वा धर्मपुत्रः सहानुजः। धृतराष्ट्रो युयुत्सुः सूतः शारद्वतः पृथा। गान्धारी द्रौपदी ब्रह्मन् सुभद्रा चोत्तराकृति। अन्याश्च जामयः पाण्डोर्ज्ञातयः ससुताः स्त्रियः। प्रत्युज्जग्मुः प्रहर्षेण प्राणं तन्व इवागतम्। अभिसंगम्य विधिवत् परिष्वङ्गाभिवादनैः मुमुचुः प्रेम बाष्पौघं विरहौतकण्ठ्यकातराः। राजा तमर्हयाञ्चक्रे कृताशनपरिग्रहम्। तं भुक्तवन्तं विश्रान्तमासीनं सुखमासने। प्रस्रयावनतो राजा राहतेषां च शृण्वताम्। युधिष्ठिरो उवाच। अपि स्मरथ नो युष्मत् पक्षच्छायासमेधितान्। विपदगणाद्विषाग्न्यादैर्मोचिता यतः समात्रिकाः। कया वृत्त्या वर्तितं वश शरद्भिः क्षितिमण्डलम्। तीर्थानि क्षेत्रमुख्यानि सेवितानिह भूतले। भवद्विधा भागवतास्तीर्थभूताः स्वयं विभो। तीर्थीकुर्वन्ति तीर्थानि स्वान्तहस्थेन गदाभृता। अपि नः सुहृदस्तातो बान्धवाः कृष्णदेवताः। दृष्टाः श्रुता वा यदवः स्वपुर्यां सुखमाशते। इत्युक्तौ धर्मराजेन सर्वं तत् समवर्णयतौ। यथानुभूतं क्रमशो विना यदुकुलक्षयं। नन्वप्रियं दुर्विषहं नृणां स्वयमुपस्थितम्। नावेदयत सकरुणौ दुःखितान् द्रष्टुमक्षमः। कञ्चित् कालमथावात्सीत् सत्कृतो देववत्सुखम्। भ्रातुर्ज्येष्ठस्य श्रेयस्कृत् सर्वेषां प्रीतिमावहन्। अबिभ्रदर्यमादण्डं यथावदघकारिषु। यावद्दधार शूद्रत्वं शापादवर्षशतं यमः। युधिष्ठिरो लब्धराज्यौ दृष्ट्वा पौत्रं कुलन्धरम्। भ्रातृभिर्लोकपालाभैर्मुमुदे परया श्रिया। एवं गृहेषु शक्तानां प्रमत्तानां तदीहया। अत्यक्रामद्विज्ञातः कालः परमदुस्तरः। विदुरस्तदभिप्रेत्य धृतराष्ट्रमभाषत। राजन्निर्गम्यतां शीघ्रं पश्येदं भयमागतम्। प्रतिक्रिया न यस्येहौ कुतश्चित् कर्हिचित् प्रभो। स एव भगवान् कालः सर्वेषां नः समागतः। येन चैवाभिपन्नोऽयं प्राणैः प्रियतमैरपि। जनः सद्यो वियुज्येत किमुतान्यैर्धनादिभिः। पितृभ्रातृसुहृदपुत्रा हतास्ते विगतं वयः। आत्मा च जरया ग्रस्तः परगेहमुपाससे। अहो महीयसी जन्तोर्जीविताशायया भवान्। भीमापवर्जितं पिण्ड मा दत्ते गृहपालवतौ। अग्निर्निसृष्टो दत्तश्च गरोदाराश्च दूषिताः। हृतं क्षेत्रं धनं येषां तद्दत्तैरशुभिः कियतौ। तस्यापि तव देहोऽयं कृपणस्य जिजीविषोः। परेत्यनिच्छतो जीर्णो जरया वा शशि इव
गतस्वार्थमिमं देहं विरक्तो मुक्तबन्धनः अविज्ञातगतिर्जह्यात् शवै धीर उदाहृतः यः शकात् परतो वेह जातनिर्वेद आत्मवान् हृदि कृत्वा हरिं गेहात् प्रव्रजेत् स नरोत्तमः अथोदीचिं दिशं यातु स्वैरज्ञातगतिर्भवान् इतोर्वाक् प्रायशः कालः पुंसां गुणविकर्षणः एवं राजा विदुरेणानुजेन प्रज्ञाचक्षुर्बोधित आजमीढः छित्त्वा स्वेषु स्नेहपाशान्द्रढिम्नौ निश्चक्राम भ्रातृसंदर्शिताध्वा पतिं प्रयान्तं सुबलस्य पुत्री पतिव्रता चानुजगाम साध्वी हिमालयं न्यस्तदण्डप्रहर्षं मनस्विनामिव शतसंप्रहारः अजातशत्रुः कृतमैत्रो हुताग्निर्विप्रान् नत्वा तिलगो भूमिरुक्मैः गृहं प्रविष्टो गुरुवन्दनाय न चापश्यत् पितरौ सौबलिं च तत्र सञ्जयमासीनं पप्रच्छोदविघ्नमानसः गावल्गणे क्व नस्तातो वृद्धो हीनश्च नेत्रयोः अम्बा च हतपुत्रार्ता पितृभ्यः क्व गतः सुहृतौ अपि मय्यकृतप्रज्ञे हतबन्धुः सभार्यया आशंसमानः समलं गङ्गायां दुःखितो पततौ पितर्युपरते पाण्डौ सर्वान्नः सुहृदः शिशून् अरक्षतां व्यसनतः पितृभ्यौ क्व गतावितः सूतो उवाच कृपया स्नेहवैक्लव्यात् सूतो विरहकर्षितः आत्मेश्वरमचक्षाणो न प्रत्याहाति पीडितः विमृज्याश्रोणिपाणिभ्यां विष्टभ्यात्मानमात्मनाम् अजातशत्रुं प्रत्योचे प्रभोः पादावनुस्मरन् सञ्जय उवाच नाहं वेद व्यवसितं पित्रोर्वः कुलनन्दनौ गान्धार्या वा महाबाहो मूषितोऽस्मि महात्मभिः अथा जगाम भगवान् नारदः सह तुम्बुरुः प्रत्युत्थायाभिवाद्याः सानुजोऽभ्यर्चयन्निवौ युधिष्ठिरो उवाच नाहं वेद गतिं पित्रोर्भगवन् क्व गतावितः अम्बा वा हतपुत्रार्ता क्व गता च तपस्विनी कर्णधार इवापारे भगवान् पारदर्शकः अथा बभाषे भगवान् नारदो मुनिषत्तमः मा कञ्चन शुचो राजन् यदीश्वरवशं जगतौ लोकाः सपाला यस्येमे वहन्ते बलिमीशितुः ससंयुनक्ति भूतानि स एव वियुनक्ति च यथा गावो नशी प्रोतास्तन्त्यां बद्धाः स्वदामभिः वाक्तन्त्यां नामभिर्बद्धा वहन्ति बलिमीशितुः यथा क्रीडोपस्कराणां संयोगविगमाविहौ इच्छया क्रीडितुः स्यातां तथैवेषेच्छया नृणां यन्मन्यसे ध्रुवं लोकौ मद्ध्रुवं वा न चोभयं सर्वथा न हि शोच्यास्ते स्नेहादन्यत्र मोहजात् तस्माज्जह्यङ्गवैक्लव्यौ मज्ञानकृतमात्मनः कथं त्वनाथाः कृपणा वर्तेरंस्ते च मां विना कालकर्मगुणाधीनो देहोऽयं पाञ्चभौतिकः कथमन्यास्तु गोपायेत् सर्पग्रस्तो यथा परम् अहस्तानि सहस्तानामपदानि चतुष्पदां
फल्गोनि तत्र महतां जीवो जीवस्य जीवनं तदिदं भगवान् राजन् नेक आत्मात्मनां स्वदृकौ अन्तरोऽनन्तरो भाति पश्यतं माययोरुधा सोऽयमद्य महाराजौ भगवान् भूतभावनः कालरूपोऽवतीर्णोऽस्यामभावाय सुरद्विषाम् निष्पादितं देवकृत्यौ मवशेषं प्रतीक्षते तावदयूयमवेक्षध्वं भवेद् यावदिहेश्वरः धृतराष्ट्रः सह भ्रात्रा गान्धार्या च स्वभार्यया दक्षिणेन हिमवत् ऋषीणामाश्रमं गतः स्रोतोभिः सप्तभिर्या वै स्वरधुनी सप्तधा व्यधात् सप्तानां प्रीतये नाना सप्तस्रोतः प्रचक्षते स्नात्वानुशवनं तस्मिन् भूत्वा चाग्नीन् यथाविधि अभक्ष उपशान्तात्मा स आस्ते विगतैषणः जिताशनो जितश्वासः प्रत्याहृतषडिन्द्रियः हरिभावनया ध्वस्त रजः सत्त्वतमोमलः विज्ञानात्मनि संयोज्य क्षेत्रज्ञे प्रविलाप्यतं ब्रह्मण्यात्मानमाधारे घटाम्बरमिवाम्बरे भस्तमाया गुणोदरको निरुद्धकरणाशयः निवर्तिताखिलाहार आस्ते स्थाणुरिवाचलः तस्यान्तरायो मैवाभूः संन्यस्ताखिलकर्मणः शवा अद्यतनादराजन् परतः पञ्चमेहनि कलेवरं हास्यति स्वं तच्च भस्मे भविष्यति दह्यमानेऽग्निभिर्देहे पत्युः पत्नी सहोटजे बहिः स्थिता पतिं साध्वी तमग्निमनुवेक्ष्यति विदुरस्तु तथाश्चर्यं निशाम्य कुरुनन्दनौ हर्षशोकयुतस्तस्माद् गन्तातीर्थनिषेवकः इत्युक्त्वाथारुहत स्वर्गं नारदः सह तुम्बुरुः युधिष्ठिरो वचस्तस्यौ हृदि कृत्वा जहात्सुचः। ॐ जय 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 श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथम स्कन्धे त्रयोदशः। श्रीनारायणार्पणमस्तु।